ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीमदन्नम्भट्टविरचितः तर्कसङ्ग्रहः। निधाय हृदि विश्वेशं, निधाय हृदि विश्वेशं, विधाय गुरुवन्दनं, विधाय गुरुवन्दनं, बालानां सुखबोधाय, बालानां सुखबोधाय, क्रियते तर्कसङ्ग्रहः, क्रियते तर्कसङ्ग्रहः। सव्यभिचारविरुद्धसत्प्रतिपक्षासिद्धबाधिताः पञ्चहेत्वाभासाः। सव्यभिचारविरुद्धसत्प्रतिपक्षासिद्धबाधिताः पञ्चहेत्वाभासाः। सव्यभिचारो नैकान्तिकः, सव्यभिचारो नैकान्तिकः, सत्रिविधः साधारणासाधारणानुपसंहारि भेदात्। सत्रिविधः साधारणासाधारणानुपसंहारि भेदात्। तत्र साध्याभाववद्वृत्तिः साधारणो नैकान्तिकः। तत्र साध्याभाववद्वृत्तिः साधारणो नैकान्तिकः। यथा पर्वतो वह्निमान् प्रमेयत्वादिति, यथा पर्वतो वह्निमान् प्रमेयत्वादिति, प्रमेयत्वस्य वह्न्यभाववति ह्रदे विद्यमानत्वात्। प्रमेयत्वस्य वह्न्यभाववति ह्रदे विद्यमानत्वात्। सर्वसपक्षविपक्षव्यावृत्तो साधारणः, सर्वसपक्षविपक्षव्यावृत्तो साधारणः। यथा शब्दो नित्यः शब्दत्वादिति, यथा शब्दो नित्यः शब्दत्वादिति, शब्दत्वं हि सर्वेभ्यो नित्येभ्यो नित्येभ्यश्च व्यावृत्तं शब्दमात्रवृत्ति। यथा शब्दो नित्यः शब्दत्वादिति, शब्दत्वं हि सर्वेभ्यो नित्येभ्यो नित्येभ्यश्च व्यावृत्तं शब्दमात्रवृत्तिः। अन्वयव्यतिरेकदृष्टान्तरहितोऽनुपसंहारी, अन्वयव्यतिरेकदृष्टान्तरहितोऽनुपसंहारी। यथा सर्वमनित्यं प्रमेयत्वादिति, यथा सर्वमनित्यं प्रमेयत्वादिति, अत्र सर्वस्यापि पक्षत्वात् दृष्टान्तो नास्ति, अत्र सर्वस्यापि पक्षत्वात् दृष्टान्तो नास्ति। साध्याभावव्याप्तो हेतुर्विरुद्धः, साध्याभावव्याप्तो हेतुर्विरुद्धः। यथा शब्दो नित्यः कृतकवत्वादिति, यथा शब्दो नित्यः कृतकवत्वादिति, कृतकत्वं हि नित्यत्वाभावेन नित्यत्वेन व्याप्तं, कृतकत्वं हि नित्यत्वाभावेन नित्यत्वेन व्याप्तम्। यस्य साध्याभावसाधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः, यस्य साध्याभावसाधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः। यथा शब्दो नित्यः श्रावणत्वात् शब्दवत्, यथा शब्दो नित्यः श्रावणत्वात् शब्दत्ववत्, यथा शब्दो नित्यः श्रावणत्वात् शब्दत्ववत्, शब्दो नित्यः कार्यत्वात् घटवत्, शब्दो नित्यः कार्यत्वात् घटवत्। असिद्धस्त्रिविधः, आश्रयासिद्धस्वरूपासिद्धो व्याप्यत्वासिद्धश्चेति। असिद्धस्त्रिविधः, आश्रयासिद्धस्वरूपासिद्धो व्याप्यत्वासिद्धश्चेति। आश्रयासिद्धो यथा गगनारविन्दं सुरभ्यरविन्दत्वात् सरोजारविन्दवत्। आश्रयासिद्धो यथा गगनारविन्दं सुरभ्यरविन्दत्वात् सरोजारविन्दवत्। अत्र गगनारविन्दमाश्रयः, अत्र गगनारविन्दमाश्रयः, स च नास्त्येव, स च नास्त्येव। स्वरूपासिद्धो यथा, स्वरूपासिद्धो यथा शब्दो गुणश्चाक्षुषत्वात्, शब्दो गुणश्चाक्षुषत्वात्, अत्र चाक्षुषत्वं शब्दे नास्ति शब्दत्वस्य श्रावणत्वात्, अत्र चाक्षुषत्वं शब्दे नास्ति शब्दत्वस्य श्रावणत्वात्। सोपाधिको हेतुर्व्याप्यत्वासिद्धः, सोपाधिको हेतुर्व्याप्यत्वासिद्धः। साध्यव्यापकत्वे सति साधनाव्यापकत्वमुपाधित्वम्, साध्यव्यापकत्वे सति साधनाव्यापकत्वमुपाधित्वं साध्यसमानाधिकरणात्यन्ताभावाप्रतियोगित्वं साध्यव्यापकत्वं साध्यसमानाधिकरणात्यन्ताभावाप्रतियोगित्वं साध्यव्यापकत्वं साधनवन्निष्ठात्यन्ताभावप्रतियोगित्वं साधनाव्यापकत्वं साधनवन्निष्ठात्यन्ताभावप्रतियोगित्वं साधनाव्यापकत्वं पर्वतो धूमवान् वह्निमत्वात् इत्यत्र आर्द्रेन्धनसंयोग उपाधिः। पर्वतो धूमवान् वह्निमत्वात् इत्यत्रार्द्रेन्धनसंयोग उपाधिः। तथा हि यत्र धूमस्तत्रार्द्रेन्धनसंयोग इति साध्यव्यापकता। तथा हि यत्र धूमस्तत्रार्द्रेन्धनसंयोग इति साध्यव्यापकता। यत्र वह्निस्तत्रार्द्रेन्धनसंयोगो नास्ति अयोगोळके आर्द्रेन्धनसंयोगाभावादिति साधनाव्यापकता। यत्र वह्निस्तत्रार्द्रेन्धनसंयोगो नास्ति अयोगोळके आर्द्रेन्धनसंयोगाभावादिति साधनाव्यापकता। एवं साध्यव्यापकत्वे सति साधनाव्यापकत्वादार्द्रेन्धनसंयोग उपाधिः। एवं साध्यव्यापकत्वे सति साधनाव्यापकत्वात् आर्द्रेन्धनसंयोग उपाधिः। सोपाधिकत्वाद्वह्निमत्वं व्याप्यत्वासिद्धं। सोपाधिकत्वाद्वह्निमत्वं व्याप्यत्वासिद्धं। यस्य साध्याभावः प्रमाणान्तरेण निश्चितः स बाधितः। यस्य साध्याभावः प्रमाणान्तरेण निश्चितः सः बाधितः। यथा वह्निरनुष्णो द्रव्यत्वाज्जलवत्। यथा वह्निरनुष्णो द्रव्यत्वाज्जलवत्। अत्रानुष्णत्वं साध्यं तदभाव उष्णत्वं स्पार्शनप्रत्यक्षेण गृह्यते इति बाधितत्वम्। अत्रानुष्णत्वं साध्यं तदभाव उष्णत्वं स्पार्शनप्रत्यक्षेण गृह्यते इति बाधितत्वम्। अत्रानुष्णत्वं साध्यं तदभाव उष्णत्वं स्पार्शनप्रत्यक्षेण गृह्यते इति बाधितत्वम्।